नारायणाय विद्महे वासुदेवाय धीमहि तन्माविष्णुप्रचोदयात् दशकम् इ लक्ष्मीस्वयंवरव गरलं तरलानलं पुरस्ताज्जलधेरुद्विजगाळकालकूडम् अमरस्तु दिवादमोदनिघ्नो गिरिशस्तन्निपपो भवत्प्रियार्थं विमधत्सु सुरासुरेषु जाता सुरभिस्तामृषिषु न्यधास्त्रिधामन् भरत्नम् द्विदरुष्ट्याप्सरस दानि जगदीश भवत्परा तदानी कमनीया कमला बभूवदेवी कमलामवलोक्यां विलोला सकलोऽपि स्पृहयां बभूवलोकः त्वयि दत्तहृदे तदैव देव्यै त्रिदशीन्द्रो मणिपीठिकां व्यतारित् सकलो बहृदाभिषेचनीयैर्यशयस्तां श्रुतिगीर्भिरभ्यषिञ्जम् अभिषेकजलानुपादिमुग्धत्वदपाङ्गैरवभूषिताङ्गवल्ली मणिकुण्डलपीतचेलहार प्रमुखैस्तामम राधयोन्मभूषम् वरणस्रजमात्तबृन्दनादां दधति सा कुजकुम्भमन्दयानां पदसिञ्चितमञ्जुनूपुरा त्वां कलितव्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृष्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला पुरसा तरसा भुवनानां जननीमनन्यभावा त्वदुरो विलसत्तदीक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अतिमोहनविभ्रमातदानीं मदयन्ति खलु वारुणी निरागात् तमस पदवीमदा त्वमेनामधिसम्माननया महासुरेभ्याम् तरुणाम्बुदसुन्दरस्तदात्वं ननु धन्वन्दरिरुत्थितोऽम्बुराशे अमृतं कलशे वहन् कराभ्यामखिलातिं हरमारुदालयेश